निरंजन भवान् आरम्भं करोतु। तेनाक्षरक्षमाम्नाय मधिगम्यं महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्ते परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। पश्यामि ईषदसमाप्तो कल्पदेश्यदेशीयरः इति सूत्रपर्यन्तम् अस्माकं वर्गः आगतः इति मन्ये। ततः अग्रे अस्माभिः गन्तव्यमस्ति। अस्तु। विभाषा सुपो बहुच् पुरस्तात्तु इति अग्रिमं सूत्रम्। विभाषा सुपः बहुच् पुरस्तात् इति पदच्छेदः। ईषदसमाप्तिविषयः। पूर्वमपि ईषदसमाप्तिविषयः आसीत्, अर्थात् समाप्ति नास्ति किञ्चित् न्यूनम् इत्यर्थः। समाप्तिप्रायः इति, अथवा पूर्णं नास्ति कुत्रचित् किञ्चित् न्यूनता अस्ति इत्यर्थे। तस्मिन् अर्थे तत्र किम् उक्तम्? ईषदसमाप्तिविशिष्टे अर्थे सुबन्तात् बहुच् वा स्यात्। विधेयांशः बहुच् ईषदसमाप्तौ इति पूर्वसूत्रात् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वं तत्र अनुवृत्तिः भवति। वैकल्पिकं सूत्रम्। अत्र एतदेक विशेषः, एषः एक विशेषः। सामान्यतः प्रत्ययाः प्रकृतेः प्रातिपदिकात् परं भवति। यथा वयं जानीमः ज्ञाप्रातिपदिकादि नियमः अस्ति। अस्य सूत्रस्य वैशिष्ट्यं नाम अत्र बहुच् इति प्रत्ययः प्रातिपदिकात् परं न भवति, प्रातिपदिकात् पूर्वं भवति इति एतस्य वैशिष्ट्यम्। अर्थात् अत्र बहुच् इति प्रत्ययः भवति, तद् प्रातिपदिकात् पूर्वं भवति, न तु प्रातिपदिकात् परं। तदेव ईषदसमाप्तिविषये विशिष्टे अर्थे सुबन्तात् बहुच् इति प्रत्ययः। बहुच् इति प्रत्यये चकारः इत्संज्ञकः अवशिष्यते बहु। ईषदसमाप्तिविशिष्टे अर्थे सुबन्तात् बहुच् विकल्पेन स्यात्। स च प्रागेव इति उक्तम्। स च प्रागेव, प्राक् इत्युक्ते पूर्वं। कस्य पूर्वं? प्रातिपदिकात् पूर्वं भवति, न तु परतः। परं न भवति, न तु परतः। ईषदसमाप्तिविशिष्टे अर्थे सुबन्तात् बहुच् वा स्यात्, स च प्रागेव, पूर्वं भवति, न तु परतः इति सूत्रार्थः। सूत्रार्थः स्पष्टः। अर्थात् विषयः तु पूर्वमुक्तविषयः एव, कुछ कम ईषदसमाप्तौ, ईषदसमाप्ति इति। ईषदसमाप्ति विशिष्टे अर्थे सुबन्तात् बहुच् प्रत्ययः स्यात्। स च प्रागेव, पूर्वं भवति, न तु परतः। तत्र परं न भवति इति आशयः। तत्र पश्यामः, तस्य उदाहरणं पश्यामः। एवमस्ति, ईषदूनः पटुः इति। अर्थात् पटु नास्ति, किञ्चित् न्यूनमस्ति। अर्थात् पटुत्वम् ईषदूनः पटुः।
किंचित कुछ कम चतुर ईशतूनः पटुः इति अस्ति। तावत् चतुरः नास्ति, किञ्चित् न्यूनः अस्ति इत्यर्थे ईशदूनः पटुः इत्यर्थे पश्यतु, पटुशब्दात् बहुज प्रत्ययः, बहुज प्रत्ययः, बहुज प्रत्ययः कुत्र भवति इति एतादृश नियमानुसारं पूर्वं भवति, पटुशब्दात् पूर्वं भवति। तर्हि बहु पटुः इति रूपं भवति। बहु, बहुज पटु, चकारस्य संज्ञालोपः, बहु पटु, बहुपटु, बहुपटु इति भवति। तस्मात् सुप्रत्यये ऋत्वे विसर्गे बहुपटुः इति रूपं भवति। वैकल्पिकं सूत्रम् एतत्। तस्मात् पक्षे कल्पप् इत्यादि प्रत्ययाः भवन्ति। कल्पः भवति चेत् पटुशब्दात् अनन्तरं भवति कल्पः, पटुकल्पः इति रूपं। यदा वयं यशस्कल्पम् इत्यादिकं दृष्टवन्तः तद्वत् पटुकल्पः इति। सूत्रे सुपः इति दत्तमस्ति। सुपः इत्यस्य पदप्रयोजनं प्रतिपादयति। तस्य दलप्रयोजनम् अस्ति। तत्र एतदुक्तं सुपः इति अत्र तिङन्तविषयः नास्ति। कारणम् ईषदसमाप्तौ इति पूर्वसूत्रे तु कल्प प्रत्यादि प्रत्ययः तत्र तिङन्तादपि भवति स्म। अत्र तु तथा नास्ति। बहुप्रत्ययः बहुच प्रत्ययः तिङन्ताद् न भवति, तिङन्ताद् न भवति, तत् केवलं सुबन्तादेव भवति इति दर्शयितुं सुपः इति प्रयोगः कृतः। तेन कारणेन पश्यतु, पटु यजति इति प्रयोगः न भवति। यजति कल्पं भवति, यजति कल्पं भवति, परन्तु पटु यजति इति, क्षम्यतां, बहु यजति इति प्रयोगः न भवति। बहुज प्रत्ययः तिङन्तात् न भवति इत्याशयः। तद्दर्शयितुं तत्र सूत्रे किं दत्तं, तत्र अयं शब्दः उक्तः अस्ति। तर्हि तत्र पटुशब्दात् सुबन्तात् प्राक् बहुचि कृते प्रातिपदिकावयवत्वात् सुपूलिति तत्र एवं भवति। अस्तु, प्रकारवचने जातीयर इति अग्रिमं सूत्रम्। प्रकारवचने जातीयर प्रत्ययः प्रकारवान् अर्थात् एवमेवं दृश्यते इति प्रकारवान् प्रकारं दर्शयति, तस्मिन् प्रकारवति प्रकारविशिष्टे अर्थे इत्यर्थः। प्रकारवति जातीयर प्रत्ययः भवति। जातीयर इति एकः प्रत्ययः, जातीयर इति प्रत्ययः। एषः प्रत्ययः किञ्चित् नवीनः नास्ति। आन्महतः समानाधिकरण जातीययोः इति सूत्रं भवद्भिः पठितं स्यात् कुत्र समासप्रकरणे। आन्महतः समानाधिकरण जातीययोः तत्र अस्ति। अस्तु, प्रकारवचने जातीयर प्रकारवती च अयं। धाल् तु प्रकारार्थे धाल् इति प्रत्ययः अपि पूर्वम् आगतः अस्ति। प्रकारार्थे धाल् इति, तथा, यथा इत्यादि रूपाणि वयं दृष्टवन्तः प्रकारार्थे। तर्हि प्रकारवती च अयम् इति प्रकारविशिष्टे अर्थे, प्रकारविशिष्टे अर्थे सुपः इति अनुवर्तते। जातीयर तथा धाल् प्रकारवचने जातीयर प्रत्ययः भवति इति उक्तं। तत्र स्पष्टम्। तत्र प्रकारवचने धाल् इत्यतः अस्य वैलक्षण्यं वदति। अर्थात् प्रकारवचने धाल् इत्यपि उक्तमस्ति, तर्हि प्रकारवचने धाल् इत्यपि अस्ति, प्रकारवचने जातीयर इत्यपि अस्ति। तर्हि एतयोः मध्ये किं वैलक्षण्यम् इति विषये अत्र उक्तमस्ति। प्रकारवति चायं तत्र धाल् तु प्रकारमात्रे इति। तत्र एवमस्ति, प्रकारविशिष्टे अर्थे सुबन्धात् जातीयर प्रत्ययः भवति इत्यर्थः। प्रकारस्य कः अर्थः? प्रकारः नाम
एकं तु सादृश्यम्, अपरं तु भेदः इति प्रकारः। प्रकारस्य अर्थद्वयम्। प्रकार नाम किं किम् अर्हति? उभयम् वस्तुतः समानार्थं भवति, परन्तु किञ्चित् ईषत् दर्शनीयम् इति कृत्वा अत्र प्रकारवति इति उक्तम्। प्रकारः अर्थः सदृश्यम् एवं भेदः। केवलं प्रकारः इति दर्शनीयं भवति, तत्र धाल् इति भवति। प्रकारवान् इति यत्र दर्शनीयं भवति, तत्र जातीयः प्रत्ययः भवति इति वैलक्षण्यम्। केवलं प्रकारं दर्शयितुं धाल् प्रत्ययः। प्रकारविशिष्टम् अर्थात् प्रकारवान् कश्चन व्यक्तिविशेषः। प्रकारवान् पश्यतु, तत्र पटुजातीयः इति भिन्नः प्रयोगः। परन्तु यथा तथा धाल् इति किञ्चित् भिन्नः प्रयोगः। तत्र एकः प्रकारः एव, यथा राजा तथा प्रजा। तत्र किमस्ति? तत्र एकः प्रकारं दर्शयति। परन्तु पटुजातीयः इत्यत्र पटुप्रकारः दर्श्यते इति तस्य वैलक्षण्यं भवति। तदेव धाल् तु प्रकारमात्रे, धाल् तु प्रकारमात्रे इति उक्तम्। प्रकारवती अयमर्थः, धाल् तु प्रकारमात्रे इति अर्थः। परन्तु मनोरमाकारस्य पक्षे तु उभयमपि प्रकारवती इति न्याय्यम् इति। किमर्थम्? अविशेषात्। तत्र पश्यतु, स्पष्टं वदति सः, वस्तुतस्तु उभयमपि प्रकारवती इति न्यायम्। अविशेषात् मनोरमाकारस्य पक्षे कोऽपि भेदः नास्ति द्वयोः मध्ये, अर्थात् एतत् समानमित्येव अर्थः। अन्यथा तथा इत्यत्र सः प्रकारः इत्येव अर्थः स्यात्, प्रकारवान् इत्यर्थः न भवति इति तत्र एवम् आचार्यः वदति। तत्र एवं भिन्नभिन्नपक्षः तत्र अस्ति, अस्माभिः तावदेव द्रष्टव्यम्। इतोपि पर्याप्तं। तत्र पटुप्रकारः पटुजातीयः इति, तत्र पटुप्रकारः इत्यर्थे पटुजातीयः इति प्रयोगः। पटुसदृशः, पटुप्रकारः, पटुसदृश, चतुर जैसे इस अर्थ में एतस्मिन् अर्थे पटुप्रकारः। पटु इति शब्दात् जातीयः प्रत्ययः। पटु इति शब्दात् जातीयः प्रत्ययः। पटुजातीयः इत्यस्य लोपः भवति। सुप्रत्ययरुक्ते विसर्गे पटुजातीयः इति प्रयोगः भवति। अग्रिमं सूत्रं प्रागिवात् कः अधिकारसूत्रमस्ति। प्राक् इवात् कः इति। इवात् इत्युक्ते तत्र स्वार्थिकप्रकरणस्य प्रथमं सूत्रम् अस्माभिः ज्ञातव्यम्। इवात् इत्युक्ते इवे प्रतिकृतौ इति सूत्रपर्यन्तम् इति सूत्रात् प्राक् इत्यर्थः। इवात् प्राक्। इवात् इत्युक्ते इव शब्दः कुत्र भवति? अग्रे सूत्रे 5396 इवे प्रतिकृतौ इति सूत्रं 2051 1500-द्विसहस्रतमं सूत्रं स्वार्थिकप्रकरणस्य प्रथमं सूत्रं। तस्मात् पूर्वसूत्रपर्यन्तम् अवक्षेपणे कन् इति सूत्रपर्यन्तं किं भवति? अवक्षेपणे कन् इति सूत्रपर्यन्तम् एतस्य सूत्रस्य अधिकारः भवति। इवे प्रतिकृतौ इत्यतः प्राक् अधिकारः। कः अधिकारः भवति? तदनुसारम् एतस्य कः अद्य अधिकारः भवति?
तत्र अवक्षेपणे कन् पर्यन्तं तत्र एतस्य अचिकारः भवति इति ककारः। इव शब्दः तद्घटितसूत्रपरः इति मत्वा आह इति। कप् प्रत्ययः भवति, क इति तत्र सर्वत्र भवति इति आशयः। तत्र पूर्णविवरणम् इतोपि अग्रे भविष्यति। तावत्पर्यन्तम् एतस्य अधिकारः अस्ति इति उक्तं। तेन अधिकारेण किं भवति इति वयं पश्यामः। तदग्रिमसूत्रे तस्य उदाहरणात् वयं स्पष्टम् अवगन्तुं शक्नुमः। अग्रिमं सूत्रं बहु प्रसिद्धं सूत्रमस्ति। अव्यय सर्वनाम्नाम् अगच् प्राक्टेः इति सूत्रम्। अव्यय सर्वनाम्नाम् अगच् प्राक्टेः इति सूत्रम्। अव्यय सर्वनाम्नाम् अगच् प्राक्टेः। प्रागिवात् इति अनुवर्तते। अत्र तस्य अधिकारः भवति इव पर्यन्तं। तत्र अव्यय सर्वनाम्नाम् अव्ययानां तथा सर्वनाम्नां तत्र अप्रातिपदिकात् तदनन्तरं सुपः इति अनुवर्तते। अत्र तत्र एवमस्ति। तत्र कश्चन नियमः। अगच् इति प्रत्ययविधायकं सूत्रम् एतत्। अगच् प्रत्ययविधायकं सूत्रम्। तत्र एवमस्ति। प्रातिपदिकात् ततः सुपः च किं भवति? प्रातिपदिकस्य टी भागस्य अगच् प्रत्ययः भवति। टी भागात् पूर्वम् अगच् प्रत्ययः भवति। सुपः किं भवति? तत्र एवमेव सुबन्तस्य टी भागात् पूर्वमपि अगच् प्रत्ययः भवति। तर्हि कुत्र प्रातिपदिकात् पूर्वं टी भाग प्रातिपदिकस्य टी भागात् पूर्वं भवति, कुत्र सुबन्तस्य टी भागात् पूर्वं भवति इति अग्रे वक्ष्यते। कारणं प्रातिपदिकात् पूर्वं प्रातिपदिकस्य टेः अगच् प्रत्ययः भवति पूर्वं। सुबन्तस्य टेः टी भागात् पूर्वम् अगच् प्रत्ययः भवति इति अव्यय सर्वनाम्नाम् अगच् प्राक्टेः इति अस्ति। तर्हि इदानीम् एकः संशयः भवितुमर्हति। कः संशयः भवितुमर्हति? कस्मात् प्रातिपदिकात् पूर्वं भवति? कस्य प्रातिपदिकस्य टेः पूर्वं प्रत्ययः भवति? कस्य सुबन्तस्य टेः पूर्वं प्रत्ययः भवति इति संशयः भवति। अत्र तस्य कृते नियमः अस्ति। तस्य कृते नियमः तु भविष्यति अग्रे। तदग्रे प्रतिपादयति। तर्हि तिङश्च इति अनुवर्तते। तिङश्च इत्यपि अत्र अनुवर्तते। मण्डूकप्लुत्या तिङश्च इत्यपि अनुवर्तते। तर्हि सूत्रस्य मण्डूकप्लुत्या तिङश्च इति अनुवर्तते। कारणं तद् इदानीं दूरम् अभवत् खलु। तर्हि अव्यय सर्वनाम्नां तिङन्तानां च टेः प्राक् अगच् प्रत्ययः स्यात् इत्यर्थः। कुत्र भवति इति वयं पश्यामः। तदग्रे तस्य विवरणम् अस्ति। तदा वयं पश्यामः। तत्र पश्यतु। अव्यय सर्वनाम्नाम् अव्ययानां सर्वनाम्नां तिङन्तानां च टेः प्राक् अगच् प्रत्ययः स्यात् इत्यर्थः। अगच् प्रत्ययः स्यात् इत्यर्थः। कुत्र कुत्र? अव्ययानां सर्वनाम्नां पुनः किमस्ति? तिङन्तानां तत्र च टेः प्राक् अगच् प्रत्ययः भवति इति तत्र उक्तम्। अकचि ककाराद् अकारः उच्चारणार्थः। अगच् इति प्रत्ययः। तस्मात् ककारे वर्तमानः अकारः उच्चारणार्थः। चकारः इत्
ककारान्तः प्रत्ययः भवति इत्युक्ते अक् इति भवति अक् अक् इति प्रत्ययः भवति अयमपि प्रागिव अधिकारः अर्थात् कियत् पर्यन्तं तत्र प्रागिव अधिकारः इवादधिकारः पूर्वमया उक्तं तावत् पर्यन्तं भवति इव प्रतिकृतौ इति सूत्रपर्यन्तम् एतस्य अधिकारः अस्ति तत्र अधिकारः तत्र एतावत् पर्यन्तमेव सूत्रस्य अर्थः तत्र सूत्रार्थः स्पष्टं मया उक्तं तत्र किं किं वक्तव्यं पुनः तत्र वार्तिकं भवति अग्रे तदनन्तरं वयं तस्मिन् विषये अग्रे पुनः चर्चां कुर्मः इदानीं केवलम् एतस्य सूत्रस्य एतावदर्थज्ञानानन्तरं वयम् अग्रे गच्छामः तदनन्तरं यत्र उदाहरणं भवति अग्रे वार्तिकं भवति तत्र वार्तिकेन सह अस्माभिः तत्र तस्मिन् विषये पुनः अस्माभिः चर्चा करणीया अस्ति इदानीं तत्र किं किम् अस्ति सर्वनाम संज्ञक प्रातिपदिकात् तेः पूर्वम् अगच् भवति निर्दिष्ट विभक्तिषु परेषु पुनः तत्र काचित् व्यवस्था अस्ति तदग्रे पश्यामः एतस्य सूत्रस्य अधिकारः इवे प्रतिकृतौ इति सूत्रात् पूर्वपर्यन्तम् एतस्य सूत्रस्य अधिकारः भवति तर्हि अव्ययवाची सर्वनामवाची तथा तिङन्तात् अगच् एतद्विहाय अन्य शब्देभ्यः कप् प्रत्ययः भवति इत्यर्थः तदेव अधिकारस्य वैशिष्ट्यम् अर्थात् अव्ययेभ्यः अव्ययवाची शब्देभ्यः सर्वनामवाचकेभ्यः तिङन्तेभ्यः तेः प्राक् अगच् भवति तेः प्राक् अगच् भवति अन्यत्र तु कप् प्रत्ययः भवति अन्यत्र तु कप् प्रत्ययः भवति अन्य शब्देभ्यः कप् प्रत्ययः भवति तत्रापि एक वैशिष्ट्यं नाम अग्रिमं सूत्रं कस्य च दः इति अग्रिमं सूत्रम् तत्र ककारस्य स्थाने दकारादेशः भवति कस्य च दः कान्तात् कान्त अव्ययस्य अर्थात् यस्य क अन्ते भवति तस्य अव्ययस्य दकारः अन्तादेशः स्यात् अगच्छ यस्य अव्ययस्य अन्ते ककारः भवति तस्मात् तस्य अव्ययस्य दकारः अन्तादेशः भवति अत्र अव्ययम् अगच्छ इति अनुवर्तते अव्ययम् अगच्छ तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च तत्र एवमस्ति पूर्वसूत्रात् तत्र अव्ययम् इति अनुवर्तते तत्र स्वरित प्रतिज्ञा अस्ति तेन कारणेन अव्यय सर्वनाम्नाम् इति अस्ति चेदपि केवलम् अव्ययस्यैव अनुवृत्तिः भवति क्वचित् एकदेशोऽपि अनुवर्तते इति नियमः यदा एकयोगनिर्दिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति परिभाषा अस्ति तथापि तस्य अपवादः अपि अस्ति क्वचित् एकदेशोऽपि अनुवर्तते तेन स्वरितत्वप्रतिज्ञा यत्र क्रियते तत्र केवलं तस्यैव शब्दस्य अनुवृत्तिः भवति तर्हि अत्रापि स्वरितत्वप्रतिज्ञया अव्यय सर्वनाम्नाम् इत्यस्मात् केवलम् अव्ययम् इति अनुवर्तते पूर्णम् अव्यय सर्वनाम्नाम् इति अनुवृत्तिः अत्र नास्ति स्वरितबलेन तत्र अव्ययम् इति अनुवर्तते तेन तर्हि तस्य सामान्यतः अर्थः एवं भवति ककारान्त अव्ययस्य अगच् प्रत्ययः स्यात् तदनन्तरं ककारस्य स्थाने
दकारादेशः अपि भवति इति सूत्रार्थः। तदनन्तरम् अग्रिमं सूत्रमपि दृष्ट्वा अग्रे उदाहरणानि भवन्ति एकैकस्य। अज्ञाते इति अर्थः शब्दः। अज्ञाते इति सूत्रम् अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति पूर्णम् अनुवर्तते। अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति अनुवृत्ति। प्रागिवात् कः इति अधिकारः तिङः तथिताः इति सर्वं यथापूर्वं भवति। तत्र एवमस्ति अज्ञातार्थे वर्तमानात् इति अर्थः। अज्ञातार्थे वर्तमानात् विद्यमानात् सुबन्तात् स्वार्थे कप् प्रत्ययः स्यात्। अव्ययसर्वनाम्नां तिङन्तानां च टेः प्राक् अकच् स्यात्। तत्रापि ककारान्तात् अव्ययानां दकारो अन्तादेशः अपि स्यात् इति विषयत्रयम् अत्र अस्माभिः स्मरणीयं। मनोरमां पश्यामः। पश्यतु, अज्ञाते अर्थे विद्यमानात् सुबन्तात् कप् प्रत्ययः स्यात् इति सूत्रस्य अर्थः। अज्ञातार्थः कः कस्य अस्ति इति वयं न जानीमः, तस्य अज्ञातार्थः। यदा अज्ञातकर्ता इत्यादि प्रयोगं वयं कुर्मः खलु, वयं न जानीमः कस्य इति। यथा उदाहरणाय तत्र कस्य अश्वः, कस्य अयम् अश्वः, अश्वकः इति प्रयोगः। अश्वकः अश्वकः इत्युक्ते अज्ञातार्थे कस्य अश्वः इति न ज्ञायते। कश्चन अश्वः दृश्यते पुरतः, परन्तु तस्य यजमानः कः इति वयं न जानीमः। तर्हि तस्मिन् अर्थे तत्र कथं प्रयोगः भवति? अश्वकः इति प्रयोगः भवति। तर्हि पश्यतु, तर्हि किं भवति? अज्ञाते अर्थे विद्यमानात् सुबन्तात् स्वार्थे कप् प्रत्ययः स्यात् इति सूत्रार्थः। एतत् सर्वं तस्य अधिकारः। पूर्वप्रागिवात् कः इति अधिकारः। अव्ययसर्वनाम्नां तिङन्तानां च टेः प्राक् अगच् स्यात्। तत्रापि तत्र पश्यतु, अव्ययसर्वनाम्नां तिङन्तानां च अज्ञाते अर्थे तत्र टेः प्राक् अगच् स्यात्। तत्रापि ककारान्त अव्ययानां दकारो अन्तादेशः स्यात् इति पूर्णं सूत्रत्रयाणामपि अत्र समन्वयः कृतः। पश्यतु, सूत्रत्रयाणामपि समन्वयः अस्ति। अज्ञाते अर्थे विद्यमाना सुबन्ता स्वार्थे कप् प्रत्ययः स्यात्। अव्ययसर्वनाम्नां तिङन्तानां च टेः प्राक् अगच् स्यात्। तत्रापि ककारान्त अव्ययानां दकारः अन्तादेशः स्यात् इत्यर्थः। पश्यतु, तत्र प्रथमम् उदाहरणं पश्यामः। कस्य अयम् अश्वः इति प्रथमः प्रश्नः। कस्य अयम् अश्वः इत्यर्थे तत्र कस्य अयम् अश्वः स्यात् इति। अयं कस्य अश्वः प्रातिपदिकात् इत्यस्य उदाहरणम् एतत्। प्रातिपदिकात् इत्यस्य उदाहरणं, प्रातिपदिकात् कप् प्रत्ययः भवति अत्र। अज्ञातः अश्वः। अज्ञातः अश्वः इत्यर्थे प्रातिपदिकात् किं भवति? तत्र कप् प्रत्ययः भवति। कप् प्रत्ययः भवति चेत् अश्वक अनेन सूत्रेण, अज्ञाते इति सूत्रेण अत्र कप् प्रत्ययः भवति। तर्हि कप् प्रत्ययः भवति चेत् अश्वक इति रूपम्। अश्वक इत्युक्ते कस्य अश्वः इति न ज्ञायते तादृशः अश्वः, अश्वकः।
अश्वकः अज्ञाते इति सूत्रेण तत्र एवं भवति। द्वितीयम् उदाहरणम् अव्ययस्य उदाहरणम् अस्ति। अव्ययः सर्वनाम्नाम् अगच् प्राक्। यदा उच्चैः स्वार्थे अगच् प्रत्ययः, अगच् प्रत्ययः स्वार्थे भवति इति उक्तम्। तत्र विशेषार्थः नास्ति। उच्चैः नीचैः इति अव्ययद्वयम्। उच्चैः नीचैः, तर्हि उच्चैस् इति प्रातिपदिकमस्ति। तत्र वस्तुतः मूलशब्दः उच्चैस्। उच्चैस् इति अव्ययात्, उच्चैस् इति अव्ययात् अव्यय सर्वनाम्नाम् अगच् प्राक्तेः इति सूत्रेण अगच् प्रत्ययः भवति। टेः प्रथमं भवति। टेः प्रथमं भवति। टेः प्रथमम् इत्युक्ते टी नाम तत्र किमस्ति? ऐस्। उच्चैस्, उच्चैस् इत्यस्य टी ऐस्, ऐस् तः पूर्वं भवति। तर्हि कथं भवति? उच्च अक ऐस्। किं किं भवति? उच्च इति एकं रूपं भवति, पुनः प्रत्ययः अक, तदनन्तरं पुनः ऐस्। उच्च अक ऐस् इति भवति। उच्च अक ऐस् इति भवति चेत् उच्चकैस् इति भवति मिलित्वा। उच्चकैस् इति भवति मिलित्वा। उच्चकैस् सकारस्य ऋत्वे विसर्गे उच्चकैः। उच्चकैः इति भवति। एवमेवं तर्हि स्वार्थे अस्ति, तत्र विशिष्टार्थः नास्ति, स्वार्थे अस्ति अयं नियमः। तेन तद् एकम् उदाहरणम् अव्यय सर्वनाम्नाम् अगच् प्राक्तेः उच्चकैस्, तदनन्तरं पुनः नीचकैस्। नीचे क्या नीचे नीचैः, किं नीचैः इत्यर्थे नीचैस् इति भवति। नीचैस् इति भवति समाना प्रक्रिया। नीचैस् ऐस् इत्यस्मात् पूर्वम् अकच् भवति, अक् भवति, नीच अक् ऐस् नीचकैस् सकारस्य ऋत्वे विसर्गे नीचकैः इति भवति। सर्वनाम्नः उदाहरणं, सर्वनामवाची तस्य उदाहरणमस्ति सर्वके इति उदाहरणम्। सर्वके इति बहुवचनमस्ति। अज्ञाताः सर्वे इति अर्थे, अज्ञाताः सर्वे इत्यर्थे सर्वे शब्दात् अकच् प्रत्ययः भवति। सर्वे इति शब्दात् अकच् प्रत्ययः भवति। तत्र अहं पश्यामि, तत्र एकः विषयः अस्ति। सर्वे इति अस्ति, तत्र सुबन्धात् अस्ति अकच्। तदा तद् प्रक्रिया दर्शनात् पूर्वं वयम् एवं पश्यामः। तद् अग्रिमे एकं वार्तिकमस्ति, तद् एकवारं पठामः। वार्तिकमस्ति ओकार सकार भकारादौ सुपि सर्वनाम्नः टेः प्राक् अगच्, अन्यत्र तु सुबन्तस्य टेः प्राक् अगच् इति वार्तिकमस्ति। तद् वार्तिकम् एकवारम् अस्माभिः द्रष्टव्यम्। अनन्तरं वयम् एतत् पठामः चेत् किञ्चित् इतोपि सरलं भवति।
किमस्ति ओकार सकार भगारादौ सुपि ओकारादि प्रत्ययः सुप् प्रत्यये परे सक ओकार इति ओस् इति प्रत्ययः वयं जानीमः नस् ओस् आम् इति ओस् प्रत्ययः ओकारादि प्रत्ययः सुप् सकारादि प्रत्ययः सुप् सु इति सकारादि प्रत्ययः पुनः भगारादौ भ्यां भिस् भ्यस् इत्यादि प्रत्ययाः परे भवन्ति चेत् सुप् तादृश सुप् प्रत्यये परे सर्वनाम्नः टेः प्राक् अगच् भवति तत्र प्रातिपदिकात् किं भवति प्रातिपदिकात् तत्र अगच् प्रत्ययः भवति टेः पूर्वम् अन्यत्र अन्ये ये प्रत्ययाः भवन्ति औ जस् इत्यादि प्रत्ययाः यत्र भवन्ति अन्यत्र तु सुबन्तस्य टेः प्राक् भवति तत्र सुप् प्रत्ययः भवति तदनन्तरं प्राक् तदनन्तरं तस्य टेः अगच् भवति अहं पूर्वम् उक्तवान् भवन्तं कुत्रचित् प्रातिपदिकस्य टेः अगच् पूर्वम् अगच् भवति कुत्रचित् सुबन्तस्य टेः पूर्वम् अगच् भवति इति अहम् अव्यय सर्वनाम्नाम् अगच् प्राक् टेः इति सूत्रसन्दर्भे उक्तवान् तस्य नियमः एषः यदा कुत्र प्रातिपदिकस्य टेः पूर्वम् अगच् भवति कुत्र सुबन्तस्य टेः पूर्वम् अगच् भवति इत्यस्य नियमः एषः कथं तत्र ओकारादि प्रत्यये परे सुप् प्रत्यये परे सकारादि सुप् प्रत्यये परे भकारादि सुप् प्रत्यये परे च सर्वनाम्नः सर्वनामशब्दस्य इत्युक्ते सर्वनाम्नः टेः सर्वनाम्नः इति प्रातिपदिकस्य टेः प्राक् अगच् भवति अन्यत्र अन्यप्रत्ययाः यत्र भवन्ति तत्र तु सुबन्तस्य टेः प्राक् किं भवति अगच् भवति इति नियमः तत्र तेन कारणेन इदानीं वयं सर्वे इति शब्दं पश्यामः सर्वे इत्यस्य प्रत्ययः कः अस्ति जस् अस्ति जस् अस्ति इति कृत्वा किं भवति जस् अस्ति चेत् तत्र अन्यत्र तु सुबन्तस्य टेः प्राक् इति गणे भवति कारणं तत्र न तु ओकारः न तु सकारः न तु भकारः सर्वे इति बहुवचनशब्दः सर्व तर्हि तत्र जस् प्रत्ययः अस्ति जस् प्रत्ययः भवति चेत् तत्र सुबन्तात् भवति जस् प्रत्ययः भवति चेत् सुबन्तात् भवति तेन कारणेन सर्वशब्दः तस्य बहुवचनं सर्वे इति सुबन्तशब्दः सर्वे सर्वे इति सुबन्तशब्दात् किं भवति तत्र कप्रत्ययः भवति अगच् प्रत्ययः भवति क्षम्यताम् अगच् प्रत्ययः भवति तर्हि कथं भवति इति पश्यामः वयं सर्वे इति शब्दात् अगच् भवति सर्वे अन्यथा तु सर्व इत्यस्मात् भवति तस्य प्रातिपदिकं तु सर्व अस्ति परन्तु अत्र अगच् प्रत्ययः कुतः भवति अगच् प्रत्ययः सर्वे इत्यस्मात् भवति सर्वे अगच् प्रत्ययः सर्वे इति सुबन्तात् भवति तर्हि कथं भवति सुबन्तात् सर्वे इति अस्ति टी किमस्ति ए टी सर्वे शब्दस्य टी ए तस्य पूर्वम् इत्युक्ते सर्व अक ए सर्व अक ए इति भवति कारण ए इति टी ततः पूर्वम् ए इति टी ततः पूर्वम् अक् भवति अक् भवति तर्हि सर्व अक् ए सर्वके इति रूपं भवति तत्र सर्वके इति भवति अज्ञाताः विश्वे इत्यर्थे
एवमेवं सर्वनामशब्दः अस्ति विश्वशब्दः, तस्य बहुवचनं विश्वे इति। विश्वके इति भवति तत्र। एवमेव विश्वे इति भवति टी ए, तस्मात् पूर्वम् अकच्, तर्हि विश्व अक ए, विश्व अक ए, विश्वके इति रूपं भवति। एतद्वयं सुबन्धात्, सुबन्धस्य टेः प्राक् अगच् आसीत्। अन्य उदाहरणानि तत्र द्रष्टव्यं भवति। तर्हि तदनन्तरं वार्तिकं। वार्तिकस्य अर्थः तु मया उक्तः। वार्तिकविषये अस्माभिः विवरणं कृतं। तत्र पश्यतु, ओकारादौ सकारादौ बकारादौ च सुपि सर्वनाम्नः टेः प्राक् अगच्, अन्यत्र तु सुबन्धस्यैव सर्वनाम्नः प्राक् टेः प्राक् अगच् इत्यर्थः। परन्तु अत्र केचन वदन्ति इदं तु वार्तिकं युष्मदस्मत्मात्रविषयकमेव इति भाष्ये तथैव उदाहृतत्वात्। तत्र पश्यतु, केषाञ्चन मतम् एवमपि अस्ति, तत्र मतभेदः अस्ति। इदं तु वार्तिकं युष्मदस्मत्मात्रविषयकमेव इति भाष्यकारस्य मतं तदेव, भाष्ये तदैव उदाहृतम्। अन्येषां तु सर्वनाम्नां प्रातिपदिकस्यैव टेः प्रागगच् न तु सुबन्तानां, तेन सर्वकेण इत्यादि रूपाणि सिद्धानि इति ते वदन्ति। तत्र मतभेदः अस्ति, अर्थात् कुत्रचित् एवं वदति, कुत्रचित् तथा बोधति। वयं भाष्यकारस्य मतं स्वीकृत्य अग्रे गच्छामः। युष्मदस्मतोर् विषये एव अयं नियमः इति, एतस्य वार्तिकस्य आशयः तदर्थमिति इति। तदनुसारं किं पश्यामः, उदाहरणं पश्यामः। तदाधारेण युवकयोः आवकयोः इति प्रयोगः। युवकयोः आवकयोः इति युष्मकासु अस्मकासु, युष्मकाभिः अस्मदाभिः, तत्सर्वम् एतस्य उदाहरणानि। अर्थात् प्रथमम् उदाहरणमस्ति ओकारस्य उदाहरणम्, ओकारादिप्रत्ययस्य उदाहरणम्, यस्य ओकारः आदौ भवति इति। तत्र विषयत्रयम् उक्तम्। ओकारादौ सकारादौ फकारादौ सुपि सर्वनाम्नः टेः प्राक् अगच् इति उक्तम्। तर्हि तत्र पश्यतु, ओकारादि विभक्ति प्रत्यये परे, ओकारादि विभक्ति प्रत्यय परे इत्युक्ते तत्र किमस्ति, ओकारादि प्रत्यय विभक्ति इत्युक्ते ओस्, षष्ठी द्विवचनं। युवयोः इति उदाहरणं। युवयोः, तत्र युवयोः इति न भवति, युवयोः इत्यस्य तत्र किं भवति, युवयोः इति तत्र युव अन्तिम एतस्य पूर्वं भवति इत्युक्ते युव इति प्रातिपदिकं भवति। अस्मत् इति शब्दः, युष्मद् इति शब्दः, युष्मद् इति शब्दस्य पुनः भवन्तः जानन्ति तत्र प्रक्रियाः भवन्ति। तदनन्तरं युव इति भवति, युव ओस् इति भवति। तर्हि युव ओस् इति भवति चेत् युव इत्यस्य टि अकारः, तस्मात् पूर्वम् अक् भवति। तर्हि युवक, युवक ओस् इति भवति, युवक ओस्। तदनन्तरम् अन्यप्रक्रियाः भूत्वा युवकयोः इति भवति। तत्र युट्टागम, अर्थात् कुत्र भवति इति, युष्मद् अस्मद् शब्दस्य अद् इति भागः भवति, तस्मात् पूर्वम् अकच् भवति।
अन्य प्रक्रिया इदानीं विवरणार्थम् अहं न तिष्ठामि। तद् भवन्तः हलन्तपुल्लिङ्गप्रकरणे भवन्तः पठितवन्तः सन्ति। युष्मशब्दस्य अस्मशब्दस्य प्रयोग कथं प्रक्रिया इति तत् प्रक्रियां भवन्तः पश्यन्ति चेत् अवगन्तुं शक्नुवन्ति। कारणं तत्र बहूनि सूत्राणि सन्ति। तानि सर्वाणि सूत्राणि इदानीं पुनरावृत्तिः इति तु न शक्यते। तेन कारणेन अहं केवलम् एतद् वदामि, भवन्तः तत्र युष्मशब्दस्य अस्मशब्दस्य प्रक्रियां पश्यतु। तत्र अद् युष्मद् अस्मद् इत्यत्र युष्मद् इत्यत्र युद् इति भागः भवति, अस्मद् इत्यत्र अद् इति भागः भवति। तस्मात् पूर्वं तदनन्तरं तत्र अक् प्रत्ययः भवति इति युवकयोः इति। सकारादि प्रत्ययस्य एकम् उदाहरणमस्ति, अन्तिमं सुप् सुप् प्रत्ययः सकारादि प्रत्ययः। युष्मासु अस्मासु, युष्मासु अस्मासु। तत्रापि कुतः भवति? युष्मासु इति भवति, अस्मासु इति भवति, प्रातिपदिकात् भवति। तत्रापि प्रातिपदिकात् भवति अकच्, प्रातिपदिकात् भवति। पुनः भकारादि तस्य उदाहरणमस्ति युष्मकाभिः अस्मकाभिः। तत्रापि प्रातिपदिकात् प्रातिपदिकस्य टेः पूर्वं भवति। तत्रापि प्रातिपदिकस्य टेः पूर्वं भवति। तर्हि एवम् अस्ति, युवयोः आवयोः, युष्मासु अस्मासु, युष्माभिः अस्माभिः इत्यत्र सुबन्तानां टेः प्राक् अकचि युवयोः आवकयोः युष्मकासु अस्मकासु युष्मकाभिः अस्मकाभिः इत्यादि तत्र भवन्ति। अर्थात् सुपि भवति इत्यर्थः। तदनन्तरं पुनः यद् भवति तस्य तु उक्तमस्ति। अन्यत्र तु त्वयका मयका इत्यादि तत्र पश्यतु, तत्र तु सुबन्ध अनन्तरं भवति। यदा त्वया इति पूर्णरूपं भवति, त्वया इति पूर्णरूपं कृत्वा टा टा प्रत्ययः त्वया त्वया इत्यस्मात् डैरेक्ट् भवति। अर्थात् त्वया इति शब्दव्युत्पत्ति भवति परिनिष्ठितं रूपं त्वया इति, परिनिष्ठितरूपानन्तरं त्वया इत्यस्य टि आ, तस्मात् पूर्वं टि आ, तस्मात् पूर्वम् अक्, तर्हि त्वय अक् आ, त्वयका इति रूपं भवति। तत्र सुबन्ध अनन्तरं भवति। पूर्वं युवयोः इत्यत्र सुबन्धात् पूर्वम् आसीत्, सुपः पूर्वम् आसीत्। यदा युवयोः इति आसीत्, युवकयोः इति भवति। अत्र तु अन्ते गतं त्वया इत्यस्मात् मयका इति। अहं चिन्तयामि एतावत् पर्याप्तं भवति विवरणम्, अग्रे गच्छामः इति मन्ये। केवलं मम भवतां पुरतः एकमस्ति, युष्मद् अस्मत् शब्दानां प्रक्रियाम् एकवारं पश्यतु। कारणं तदिदानीम् अहं त्यजामि, तावद् विवरणं कर्तुम् इदानीं न शक्यते। तत्र अग्रिमम् एकं वार्तिकम्। अकच् प्रकरणे तूष्णीमः कां वक्तव्यः इति। अकच् प्रकरणे तूष्णीं शब्दात् अकच् प्रत्ययस्य अपवादरूपेण काम् इति आगमः भवति इत्यर्थः। तूष्णीम अस्ति इत्यर्थे, चुपचाप बैठ रहा है। तत्र किमस्ति, काम् इति आगमः भवति। काम् इति आगमः मित् अस्ति। काम् इति आगमः मकारः इत्यस्ति खलु, मकारः इत्यस्ति चेत् मित् आगमः अस्ति। मितजो अन्त्यात् परः, मितजो अन्त्यात् परः इति नियमः। तत्र वार्तिकस्य अर्थः एवमस्ति, तूष्णीम् इत्यव्ययात्
ओ तत्र काम इति अत्र सर्वत्र अहं पश्यामि कुत्रचित् एवम् आम् कुत्रचित् बहु बहु अस्तु अस्तु चिन्ता नास्ति। तत्र काम् प्रत्ययः इति विषयेपि चर्चा अस्ति। पश्यतु भवन्तः द्रष्टुं शक्नुवन्ति। अहं वदामि, अहं पश्यतु, काम् वक्तव्यः इति काम् प्रत्ययः भवति वा, काम् आदेशः भवति वा, काम् आगमः भवति वा इति विषयः अस्ति। प्रत्ययविषये तु यत्र कुत्रापि वृत्तिः अस्ति, प्रत्ययविषये वृत्तिः तु चिन्त्या इति उक्तं। काम् इति प्रत्ययः तु न भवति। किमर्थं? भाष्ये प्रत्ययशब्दस्य अदर्शनात्, भाष्ये प्रत्ययशब्दस्य अदर्शनात् मित्वम् अस्ति इति कृत्वा, किन्तु मित्वात् आगमः एव अयम् इति भाष्यकारस्य मतं। तदेकवारं दृष्टं। तर्हि मित्वाद् अकचः अपवादः, तर्हि तत्र आदेशः न भवति, अकचः अपवादरूपेण तत्र काम् इति आगमः भवति इति तस्य विवरणं द्रष्टव्यम्। पूर्वं कुत्रचित् वृत्तिग्रन्थेषु काम् इति प्रत्ययः भवति इति अस्ति। यदा अगच् इव काम् इति प्रत्ययः भवति अगचः स्थाने, तथा नास्ति। काम् इति आगमः अस्ति मित्वात्। अनन्तरं तद् वस्तुतः एतस्य अकचः अपवादः तु अस्ति एव। तर्हि कथं रूपं भवति इति पश्यामः। तत्र काम् इति अस्ति, मकारः इत्यस्ति। तर्हि तूष्णीम् इति शब्दात् भवति इति उक्तं। तूष्णीम् इति शब्दः, तूष्णीम् इति शब्दात् भवति। तूष्णीम् इति शब्दस्य अन्तिम स्वरात् पूर्वं भवति एषः आदेशः, आगमः। तूष्णीम् इत्यत्र अन्तिमः स्वरः भवति तूष्णीम् इति अस्ति। तूष्णीम् इत्यत्र किं भवति? काम्। तूष्णी इति अस्ति। मितजो अन्त्यात् परः इति नियमः। अन्तिम अच्तः अनन्तरं भवति। अन्तिम अच् नाम ईकारः। तूष्णीम् इत्यत्र अन्तिम अच् नाम मकारात् पूर्वतन ईकारः। तूष्णीम् इति ईकारः तत्र अन्तिम अच्। तदनन्तरं का इति भवति, मकारः इत्यस्ति, का इति भवति। तर्हि तूष्णी का म इति तूष्णीम् इत्यस्य मकारः। तूष्णीम् इति अस्ति खलु, तूष्णीम् इत्यस्य मकारः अस्ति। तूष्णी का म इति तूष्णीकाम् इति प्रयोगः भवति। तूष्णीम् इत्यस्य, तूष्णीम् इत्यव्ययस्य ईकारात् उपरि का इति आकारान्तः आगमः भवति इति मनोरमा। पश्यतु, अत्र अस्ति विवरणं। तूष्णीम् इत्यस्य ईकारात् उपरि का इति अकारान्त आगमः भवति, का इति अकारान्त आगमः भवति इति। शीले को मलोपश्च इति अस्ति वार्तिकम् अपरम्। शीले को कः मलोपश्च इति कप्रत्ययः भवति। शीले, शीले इत्युक्ते तूष्णीं शीलम् अस्य, तूष्णीं शीलः, तूष्णीं शीलः इति भवति। तत्र शीलं नाम स्वभावः। कश्चन कदापि अधिकं न वदति, चुपचाप उपविशति, सः तूष्णीकः, सः तूष्णीकः। तूष्णीं शीलः अस्य अस्ति इति मौनस्वभावः इत्यर्थः। मौनस्वभावः इत्यर्थः। तूष्णीम् इत्यव्ययात् कप्रत्ययः स्यात्,
मकारस्य लोपश्च शीले गम्ये इत्यर्थः। तत्र पश्यतु, तूष्णीम् इत्यव्ययात् कप् प्रत्ययः स्यात्, मकारस्य लोपः च, मकारस्य लोपः च शीले गम्ये इत्यर्थः। शीले गम्ये इत्यर्थः। शीले गम्ये इत्यर्थः। पश्यामः, प्रक्रियां पश्यामः। तत्र किमस्ति? तत्र तूष्णीमिति शब्दः। तूष्णीमिति शब्दात् किं किं भवति? तूष्णीमिति मकारस्य लोपः भवति, कप् प्रत्ययः भवति। तर्हि तूष्णीक, तूष्णीं, तूष्णीं मौनस्वभावः, शीलं नाम स्वभावः, तूष्णीकः मौनस्वभावः इत्यर्थे। तर्हि तूष्णीम् इति शब्दात् कप् प्रत्ययः भवति, मकारस्य लोपः भवति। मकारस्य लोपे सति तूष्णी इति अवशिष्यते, क क इति तत्र युज्यते। तर्हि तूष्णीकः इति रूपं भवति। तूष्णीकः पचत्त कि, जल्पत कि, धकित्, किर्कुत् इत्यादि अन्ये रूपाणि अपि सन्ति। तदपि दृष्ट्वा वयम् अत्र समापयामः चेत् तत् सूत्रं समाप्तं भवति। निमिषद्वये करिष्यामि। तत्र एतद् वस्तुतः एवम् अकच् प्रकरणे तूष्णी तस्य मकार तूष्णीमः कां वक्तव्यः इति तत्र उक्तं। तदनन्तरं तूष्णीकः इति उदाहरणमपि उक्तं। पचति इति शब्दः, पचति इति शब्दात् तत्र तिङः इत्यपि अगच् भवति इति पूर्वमुक्तं। तिङः अपि अगच् भवति इति उक्तमस्ति। तेन कारणेन तत्र पचति इति शब्दस्य तेः पूर्वम् अगच् प्रत्ययः भवति। तर्हि पचतकि इति रूपं भवति। पचति इति रूपम्, इकारः अन्तिमः ति, तस्य पूर्वम् अक्। तर्हि पचत् अक् इ, पचत् अक् इ, पचतकि इति रूपं भवति। स्वार्थे अस्ति, पचति एव पचतकि अस्ति। पचति पचतकि अर्थभेदः नास्ति, स्वार्थे अगच् प्रत्ययः भवति, एवं प्रयोगः। एवं जल्पति, जल्पति, एवं जल्पति इति शब्दस्य अपि इकारात् पूर्वम् अक्। तर्हि जल्पत् अक् इ, जल्पतकि। धिक् इति अव्ययमस्ति। धिक्, धिक् इति अव्ययम्। धिक् इति अव्ययं ककारान्त अव्ययमस्ति, कान्तम् अव्ययमस्ति। तत्र वयम् एकं सूत्रं दृष्टवन्तः। किम् इदानीं कस्य दः, ककारस्य स्थाने दकारादेशः भवति। यदा कान्तस्य, तत्र पश्यतु, कान्त अव्ययस्य दकारः अन्तादेशः स्यात् अकच् इति अस्ति। तर्हि तत्र ककारस्य स्थाने दकारः भवति। तर्हि मूलशब्दः धिक् इति अव्ययम्। धिक्, तेः पूर्वम् अक्, तेः पूर्वम् अक् इत्युक्ते ध इक् अस्ति खलु, टी, टी इक् भवति। धिक् इत्यत्र टी नाम इक्। ध अक् इक्, ध
अक् इक् तर्हि किं भवति धकिक् इति रूपं भवति धकिक् ध अक् इक् ध इति भवति तदनन्तरम् अक् इति अकच् भवति तदनन्तरं तत्र अवशिष्यते यत् टी भागः इक् टी भागः इक् मिलित्वा धकिक् इति भवति धकिक् ककारस्य स्थाने दकारादेशः भवति कान्तस्य अव्ययस्य दकारः अन्तादेशः स्यात् अगच्छ तर्हि तत्र एतस्य उदाहरणं दकारान्तादेशः भवति दकारान्तादेशः भवति चेत् तस्य पुनः चर्त्वं भवति चेत् किं भवति थकित् इति रूपं भवति थकित् इति रूपं भवति एवमेवं कान्त अव्ययस्य अपरम् एकम् उदाहरणमस्ति हिर्कुत् इति उदाहरणं हिर्कुत् हिर्कुत् इत्युक्ते हिरुक् नाना इत्यर्थे हिरुक् इति भवति हिरुक् इति अव्ययमस्ति हिरुक् हिरुक् इति अव्यये एवमेव करणीयं तत्र अन्तिम टी भागः अस्ति उक् हिरुक् हिरुक् इत्यत्र अन्तिम टी अस्ति उक् टेः पूर्वं किं भवति अक् भवति तर्हि हिर अक् उक् हिर अक् उक् हिरकुक् इति भवति हिरकुक् इति भवति हिर अक् उक् हिरकुक् इति भवति हिरकुक् इति भवति चेत् ककारस्य स्थाने दकारादेशः हिरकुद् कारण कान्त अव्ययमस्ति एतत् हिरकुत् दकारस्य स्थाने चर्त्वेन दकारः हिर्कुत् इति भवति हिर्कुत् इति